रुद्र अवतार हनुमान जी का यह महा उग्र मंत्र बजाकर एक बार भी सुन लिया तो तंत्र क्रिया, भूत प्रेत और आपका सभी शत्रु तड़प कर दम तोड़ देगा। क्योंकि हनुमान जी का यह मंत्र कोई साधारण मंत्र नहीं है भक्तों, यह वह विनाशकारी शक्ति है जो तंत्र क्रिया, भूत प्रेत और आपके सभी शत्रुओं को एक ही बार में तड़पाकर अंत कर देती है। जहां भी यह मंत्र बजता है वहां की हवा भी मंत्रमय हो जाती है और कोई भी नकारात्मक ऊर्जा वहां टिक नहीं पाती है भक्तों। किसी ने आपको टोटका करके बांधा हो या किसी ने छुपकर आपके मार्ग में बाधा डाली हो तो यह मंत्र उन सभी दुष्ट शत्रुओं का तत्कालिक विनाश करता है। क्योंकि रुद्र स्वरूप हनुमान जी की हुंकार जब इस मंत्र के माध्यम से प्रकट होती है तो तांत्रिकों की साधनाएं पलट जाती हैं, भूत प्रेत विकल होकर भाग जाते हैं और आपका गुप्त शत्रु जिसे आप पहचान भी नहीं पाते हैं वो भी तड़पने लगता है भक्तों। यह मंत्र उस रुद्र शक्ति का आह्वान है जो न्याय के लिए प्रकट होती है। जो भी सच्चे हृदय से हनुमान जी का स्मरण करता है उसके चारों ओर अग्निकवच बन जाता है और हर छल, हर दुष्ट चाल वहीं उलटकर गिर जाती है। अगर आप भी जीवन भर शत्रु समेत भूत प्रेत और काले तंत्र के जाल से मुक्त रहना चाहते हैं तो इस मंत्र को एक बार नहीं, नियम पूर्वक 11 या 21 दिन तक नित्य दिन हनुमान जी का ध्यान करते हुए एक माला जाप यानी संख्या के अनुसार पूरा 108 बार मंत्र उच्चारण पाठ को सुने। हर बार जब यह मंत्र बजेगा एक एक कर आपकी सारी बाधाएं हनुमान जी की प्रचंड शक्ति से भस्म होती जाएंगी भक्तों। सच्ची श्रद्धा भाव से पूरा श्रवण करें। रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारयत्वं रिपुन् दुष्टान् हनुमन् घोर रूप धृतम्। ओम हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारयत्वं रिपुन् दुष्टान् हनुमन् घोर रूप धृतम्। ओम हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारयत्वं रिपुन् दुष्टान् हनुमन् घोर रूप धृतम्। ओम हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारयत्वं रिपुन् दुष्टान् हनुमन् घोर रूप धृतम्। ओम हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारयत्वं रिपुन् दुष्टान् हनुमन् घोर रूप धृतम्। ओम हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारयत्वं रिपुन् दुष्टान् हनुमन् घोर रूप धृतम्। ओम हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारयत्वं रिपुन् दुष्टान् हनुमन् घोर रूप धृतम्। ओम
हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुङ्गकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तन्त्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुङ्गकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तन्त्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुङ्गकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तन्त्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुङ्गकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तन्त्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुङ्गकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तन्त्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुङ्गकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तन्त्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुङ्गकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तन्त्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुङ्गकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तन्त्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुङ्गकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तन्त्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा।
रुद्रनादं महावेगं तुंगकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तंत्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारयत्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ ह्रूं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुंगकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तंत्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारयत्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ ह्रूं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुंगकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तंत्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारयत्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ ह्रूं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुंगकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तंत्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारयत्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ ह्रूं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुंगकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तंत्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारयत्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ ह्रूं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुंगकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तंत्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारयत्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ ह्रूं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुंगकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तंत्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारयत्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ ह्रूं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुंगकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तंत्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारयत्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ ह्रूं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुंगकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तंत्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारयत्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ ह्रूं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुंगकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं
तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वम् रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वम् रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वम् रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वम् रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वम् रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वम् रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वम् रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वम् रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वम् रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वम् रिपुन् दुष्टान् हनुमन् घोररूपधृतम्
ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुङ्गकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तन्त्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुङ्गकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तन्त्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुङ्गकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तन्त्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुङ्गकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तन्त्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुङ्गकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तन्त्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुङ्गकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तन्त्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुङ्गकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तन्त्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुङ्गकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तन्त्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुङ्गकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं तन्त्रघातं भूतनाथं प्रेतविघ्नविनाशनं मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादं महावेगं तुङ्गकेशं त्रिनेत्रणं शूलपाणिं खड्गहस्तं क्रूरदंष्ट्रं भयावहं
तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम
तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ ह्रूं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ ह्रूं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ ह्रूं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ ह्रूं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ ह्रूं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ ह्रूं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ ह्रूं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ ह्रूं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ ह्रूं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम्। ॐ ह्रूं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम्
तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा
रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारयत्वम् रिपुनदुष्टान् हनुमन् घोररूपधृतम् ॐ ह्रूं क्लीं हूं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारयत्वम् रिपुनदुष्टान् हनुमन् घोररूपधृतम् ॐ ह्रूं क्लीं हूं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारयत्वम् रिपुनदुष्टान् हनुमन् घोररूपधृतम् ॐ ह्रूं क्लीं हूं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारयत्वम् रिपुनदुष्टान् हनुमन् घोररूपधृतम् ॐ ह्रूं क्लीं हूं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारयत्वम् रिपुनदुष्टान् हनुमन् घोररूपधृतम् ॐ ह्रूं क्लीं हूं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारयत्वम् रिपुनदुष्टान् हनुमन् घोररूपधृतम् ॐ ह्रूं क्लीं हूं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारयत्वम् रिपुनदुष्टान् हनुमन् घोररूपधृतम् ॐ ह्रूं क्लीं हूं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारयत्वम् रिपुनदुष्टान् हनुमन् घोररूपधृतम् ॐ ह्रूं क्लीं हूं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारयत्वम् रिपुनदुष्टान् हनुमन् घोररूपधृतम् ॐ ह्रूं क्लीं हूं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारयत्वम् रिपुनदुष्टान् हनुमन् घोररूपधृतम् ॐ ह्रूं क्लीं हूं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा। रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम्
तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेतविघ्न विनाशनम मारय त्वं रिपुन् दुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम
तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वम् रिपुनदुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वम् रिपुनदुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वम् रिपुनदुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वम् रिपुनदुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वम् रिपुनदुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वम् रिपुनदुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वम् रिपुनदुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वम् रिपुनदुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वम् रिपुनदुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम् तन्त्रघातम् भूतनाथम् प्रेतविघ्नविनाशनम् मारय त्वम् रिपुनदुष्टान् हनुमन् घोररूपधृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तन्त्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम् महावेगम् तुङ्गकेशम् त्रिनेत्रिणम् शूलपाणिम् खड्गहस्तम् क्रूरदंष्ट्रम् भयावहम्
तंत्रघातम भूतनाथम प्रेत विघ्न विनाशनम मारय त्वं रिपुन दुष्टान् हनुमन् घोर रूप धृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेत विघ्न विनाशनम मारय त्वं रिपुन दुष्टान् हनुमन् घोर रूप धृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेत विघ्न विनाशनम मारय त्वं रिपुन दुष्टान् हनुमन् घोर रूप धृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा रुद्रनादम महावेगम तुंगकेशम त्रिनेत्रणम शूलपाणिम खड्गहस्तम क्रूरदंष्ट्रम भयावहम तंत्रघातम भूतनाथम प्रेत विघ्न विनाशनम मारय त्वं रिपुन दुष्टान् हनुमन् घोर रूप धृतम् ॐ हुरुं क्लीं हुं फट् हनुमते रुद्रावताराय शत्रुहन्त्रे तंत्रच्छेदकाय प्रेतनाशकाय स्वाहा। अगर यह मंत्र आपके जीवन में कोई परिवर्तन लाने की अनुभूति कराई हो तो इसे लाइक करें, शेयर करें और चैनल को सब्सक्राइब करके इस दरबार की घंटी जरूर बजाएं भक्तों, ताकि अगली बार कोई और शक्ति आपके जीवन को छूने से पहले हनुमान जी स्वयं आपके साथ खड़े हों। श्रद्धा और धैर्य रखते हुए सही कर्म करते रहें। हनुमान जी आपको सदा सुरक्षित रखेंगे भक्तों।